सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। So we started celebrating Bhagavad Gita Jayanti this time yesterday by a beautiful, very enlightening talk by Swami Shankarananda ji. And so we want to continue that today by chanting the shlokas which our acharyas have chosen to be the most essential shlokas, important shlokas of Bhagavad Gita. So it doesn't mean other shlokas are not important. In this Kali Yuga, we have to abbreviate. Abbreviation is the name of the game in Kali Yuga, correct? Somebody asks you what is Kali Yuga, you can say abbreviation. Chota karo, chota. WhatsApp also, not 3-minute video is too much. Just 10 seconds, 15 seconds, I can handle. Okay, like that you should say. So that is called Kali Yuga. And Kali Yuga, you can't pay attention. Too much attention and all not possible. Just some. So we decided. So like that, they also know our acharyas are not, even though they have a big attention span. They are they are living for our sake only. So they said, okay, we will. We can even give you 10 most important shlokas of Bhagavad Gita. Is that what you want? You have only time for 10 shlokas? No problem. We'll do that for you. But anyway, we have this list. So today we will chant that. So over to you, Swapnaji. We'll start with Meeraji chanting the Dhyanam, and then we have 13 chanters. They go down the 108 verses. So, Meeraji, please start. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला
अश्वत्थाम विकर्ण घोर मकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयाद् पंकजं कलिमलप्रध्वंसि न श्रेयसे सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। Venkatramanji, please start. Can't hear you, Venkatramanji. Can anybody hear her? Can't hear you. Yes, we can hear you. I'm not able to hear it. I'm not able to hear? Yes, Yes. now we can. Yes, Now now we it's better. can. Now it's better. Oh, sorry. श्रीभगवानुवाच अशोच्य नन्दशोच्यत्वम् पठ्यपादां च भाषसे गदासूनगदांशुंश्च नानुशोचन्ति पण्डिताः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुम् अर्हति वेदा विनाशिनं नित्यं येनमजमव्ययम् कथं च पुरुषः पार्थ कं गादिहति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखाहनन्ताश्च बुद्धयो व्यवसायिनां कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते शङ्कोऽस्त्वकर्मणि। Sukanya. योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते। श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्ततोच्यते।
एषा भ्राम्हि स्थितः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं ऋच्छति। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः तस्मादसक्त सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परम् आप्नोति पुरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन्तु कर्तुमर्हसि श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः तस्मात् त्वमिन्द्रियान् यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। श्रीभगवानुवाच कर्मण्यः कर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना संन्यासकर्मयोगाश्च निःश्रेयस्करावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते संन्यासस्तु महाबाहो दुःखमासुमा योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् उद्धरेदुद्धरात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः यथा दीपो निवातस्थो नेङ्गते सोमपास्मृता योगिनो यजचित्तस्य युञ्जतो योगमात्मनः यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतद् आत्मन्येव वशं नयेत् सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। श्रीभगवानुवाच मय्यासक्तो
असक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञायसि तच्छृणु मत्तः परतरं नान्यदे किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु उदारा सर्व एवैते ज्ञानीत्मात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैहृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया अन्तकाले च माम् एव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति च मद्भावम् याति नास्त्यत्र संशयः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धि मामे वै सस्य संशयः राजविद्या राजगुह्यम् पवित्रमिदमुत्तमम् प्रत्यक्षावमगं धर्म्यम् सुसुखं कर्तुमव्ययम् मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम् परं भावमजानन्तः मम भूतमहेश्वरम् अविनाशि च अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। धन्यवादः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धा भावसमन्विताः तेषामेवानुकम्पार्थं महम् अज्ञाजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च यद्यद् विभूतिमतः सत्त्वं श्रीमद्ऊर्जितमेव वा ततदेवावगच्छत्वं मम तेजोंशसम्भवम् एवमेतद्यथा त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून् यदृष्टपूर्वाणि पश्याश्चर्याणि भारत अर्जुन उवाच
स्थाने ऋषिकेशस्तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः मत्कर्म कृन्मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रं क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यश्च यादृक्श्च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्याभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च श्रीभगवानुवाच ऊर्ध्वमूलमधशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् न तद्भासयते सूर्यः न शशाङ्को न पावका यद्गत्वा न निवर्तन्ते तद्धाम परमं मम तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं
कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि यतः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृशैदशेषेण यथेच्छसि तथा कुरु सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। हरि ओम तत्सत्। श्री कृष्ण। Good opportunity today to chant these shlokas. These rituals, let's call it a ritual. The word ritual, sometimes what they have done is they have given it a wrong meaning. Ritual. You are just ritualistic. Something like that, they use these words. Ritual is what is protecting Sanatana Dharma. That is why today it is still surviving. They say Sanatana Dharma is a living culture, they say. Living culture. What is the meaning of living culture? What is living? Tell me, what is living? You and I are living. How is a culture living? It is a life. Something they say. What is it? They say way of life. Yeah, way of life. They say it's a way of life. What is this way of life? What is this? It is basically we are expressing our vision of life through these shlokas, through the mantras. You look at any other part of the world, that whole tradition is gone. Gone means gone. Really, I'm telling you. And all the tribal religions had it. And they had their own chants. They had their own chants. Quietly, it all went away. So, this ritual, if you want me to call it a if you want to call me a ritualist, by all means call me a ritualist. Thanks to that ritual, I am who I am today. We can chant. Tell me in which country philosophy can be chanted. You please tell me. Any culture, any religion, any country over the last 5,000 years. You tell me one. We can come up only with the tribal, so-called tribal. We have labeled the tribal religions. So for us, all these chants are very, very, very important. That chant. Sometimes we do a puja for Sri Krishna. We do that during Janmashtami. Even here, Gita Jayanti, we can do a puja also. So that offering the flowers like this. Today, a lot of emotional problems are there with people because they have forgotten rituals. I'm telling you seriously, think about this. That connecting with Bhagavan.
You are the one that's really going to help the world, help me also. Really, that is the truth. Because you and I don't decide things. We think we decide. But the ability to decide also is Ishvara Shakti. Therefore, I must be humble and thankful first and foremost. So that's the way the day started, the right foot. And then the rest, we leave it to Bhagavan. So these are all very critical for us, especially for Vedanta students. Gita Jayanti is critical. Everybody will not celebrate Gita Jayanti. Most people won't even know that Gita Jayanti exists because it's not like Ramanavami or Janmashtami or Navaratri. They're all big. Ganesh Chaturthi, very big, very big. Let it be. We need them to be big, really big. And so we're happy that we could spend some time chanting and yesterday recalling the message of the Bhagavad Gita. We studied recently, completed about a year ago. So with that, we'll conclude this session and we have 40 minutes left. And I thought we could resume our Atma Bodha class.